ध्यायामि ध्यानं तत्पुरुषघण्टामि तन्नोऽन्त्यातो महागणापते नमः ध्यायामि ध्यानं हन्तयामि आवाहं स्नानापयामि आसनं हन्तयामि सिंहासनं हन्तयामि स्वपादारन्दयोः वाक्यं हन्तयामि हस्ते शक्तिं हन्तयामि मुखे हितां हन्तयामि स्नपैत्राम् आभोजस्नान ऊर्जधातन महेरणा इक्षते योगश्रवोर्धः तस्य पादयते नमः धीरे मातरतापोर्णेदाना शुद्धोदकस्नानं हन्तयामि औपचारिकस्नानं हन्तयामि अथाभिषेकः ॐ आप्याय स्नहते विश्वदस्नो वृष्टियं अवावादस्सङ्गधे गोपयस्नानं समर्पयामि वामदेवाय दधे अधिक्रामन्नो अकालहं जिष्णो अश्वत्यवादिनः सुरभिनो कामगणायों शिखाहतो दधति दध्यास्नवयित्वाम् अधिक्रामन्नो अकालहं जिष्णो अश्वत्यवादिनः नायोगं शिखाहतो दध्यास्नवयित्वाम् आधिक्राशधृष्टिधासा सहस्राशधा रामत्वामंसि अधिस्नानं समर्पयामि अघोरेभ्य इति आद्यम् अघोरेभ्यो तघोरेभ्यः सर्वेभ्यः सर्वधर्मेभ्यः रूपेभ्यः शुक्रमसीति आद्येन स्नपयित्वा शुक्रमसिज्योतिर्हृदयोः देवो वः सपितोत्मनात्मच्छिद्रेण वैद्यवतो सूर्यस्य रश्मिभिः आद्यस्नानं समर्पयामि तत्पुरुषायेति मधु तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् माधवादहन्तवः माध्वीर्णसन्वहदेः सूर्यः माध्वीर्गावहन्तनः मधुस्नानं समर्पयामि नाट्यं वीर्यं तदो सूर्यरश्मिः शुक्रमसीति आद्यस्नानं समर्पयामि शुक्रमसिज्योतिर्हृदयोः देवो वः सवितोत्परात्मच्छिद्रेण पवित्रेवसो सूर्यरश्मिः आद्येन स्नपयित्वा तत्पुरुषायेति मधो तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् मधुवादहन्तवः माध्वीर्णसन्वहदेः मधुमत्ताक्षरकुम्भजः मधुद्योतविदनं पिता मधुमान् भवनस्पतिर्मधुमागं सूर्यः माध्वीर्गावो भवन्तुनः नमो देव्यकापदय उमापदे नमो नमः स्वाल्पस्तिव्याय स्वादित्राय सुहवे तराम्ने मित्राय वरुणाय वायवे बृहस्पतये मधुमागं पदाभ्यः स्वादस्नापयामि यावते शिखराः सर्वाः अप्सन्तश्रयास्ताः सर्वास्ताः यावते शिखरा हृद्ये अस्यामहिव्यामदे यावन्तोष्मानोऽस्यामहिव्यां द्वादस्नानं समर्पयामि स्नपयित्वा यावते शिखते शिखता स्नपयित्वा यावते शिखताः सर्वाः अप्सन्तश्रयास्ताः सर्वास्ताः ते अस्यामहिव्यामदे यावन्तोष्मानोऽस्यामहिव्यां हवयामि अथाभिषेकः ॐ भद्रं कर्णेभिः शृणुयाम देवाः श्रीरङ्गैस्तुष्टवागीतस्तनोभिः विषेमदेवहि भृङ्गिरायुः स्वस्ति न इन्द्रावृतधष्टवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्ति शान्ति शान्तिः ॐ लं नमस्ते गणपतये त्वमेव केवलं कर्तासि त्वमेव केवलं भक्तासि त्वं साक्षादात्मा सनित्यं सत्यं वच्मि अवक्तारम् अवदातारम् अवानोटहस्यम् अवपश्चात्तादो अवपुरस्तादो अवोत्तरादादो अवदोध्यादादो अवचोद्धादादो अवद्धादादो सर्वतो मां पाहि पाहि तमन्ताद त्वं वाङ्मयस्त्वं जन्मयः आनन्दमयस्त्वं ब्रह्मयः त्वं सच्चिदानन्दाद्वितीयोऽसि प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं चेदन्तत्वो जायते सर्वं चेदन्तत्वस्तिष्ठते सर्वं चेदन्त्वैरेवेशि सर्वं चेदन्त्वैप्रत्येति तं भूमिरापोलो निलो नभः तं चिद्वारिवात्मदानि तं गुणत्रयातीतः तं देहत्रयातीतः तं कालत्रयातीतः तं मूलाधारे स्थितोऽसि नित्यं तं शक्तित्रयात्मकः आयोनियोऽध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वमग्निश्च
मत्मरोहं कालपूर्वोहं अकालो मध्यमरोहं अनुस्मारश्चान्यरोहं निरत्तरोहं नादस्सन्दानं वैशाखनेशे विद्या विद्यायत्रे छन्दः ॐ गङ्गणपतये नमः तन्नो दन्तिं प्रचोदयात् एकदन्तञ्जलहन्तं माहमङ्गलसुदायम् अरण्यवरदं हस्तैरुद्धानं मोषकत्वदं रत्नगन्धारत्नाङ्गं रक्तपुष्पैः सुबोधम् आविर्भूतं च हृष्ट्यावदे पुरुषात्मरम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः ॐ नमो पार्वते नमो सर्वये नमः महवे नमस्ते लम्बोदराय एकदन्ताय विघ्नविनाशिने शिवहताय श्रीवरदमूर्तये संयोधिते ब्रह्मभूयाहते दोषात्मस्ते महापापात्मस्ते महाप्रत्यवायात्मस्ते यदर्भविद्भवति एवं वेद ॐ हिरण्यवर्णां हरणीं सुवर्णरजस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं ज्ञानवेदो मामः तां महामहलातवेदो लक्ष्मीमर्मकामिनीं यस्यां हिरण्यं विद्येयं गामश्चं पुरुषानहम् अष्टकोटवां प्रथमद्यां हस्तिनादप्रबोधिनीं श्रियं देवीं पक्वये श्रीर्मा देवी जगदां कांसोऽस्मितां हिरण्यकाकारां पद्मे स्थितां पद्मवर्णां ताभिः पक्वये श्रियं तां पद्मिनी भवन्ते लक्ष्मीर्मे नश्यतां त्वां वर्णे अस्य फलहन्तमायान्तरायाश्च भाग्या अलक्ष्मीः उपैलमां देवशकः कीर्तिश्रमणिनाथः ईश्वरेकं सर्वभूतानां ताभ्यो पक्वये पशूनामस्तेश्रयदामितः श्रियं वाधय मे कुले मातरं पद्ममारणे मातरं श्रियं वाधय मे कुले चन्द्रां हिरण्मयीं लक्ष्मीं जगदवेदो मामः सूर्यां हिरण्मयीं लक्ष्मीं जगदवेदो मामः यस्यां हिरण्मूर्धङ्गावो दास्योश्वान् विद्येयं पुरुषानहं यश्चित् प्रयतो भूत्वा दहयादाजवन्महम् श्रियं देवी देवता पद्मान्ने पद्म ऊरु पद्माक्षि हुम्रे अम्मां वदस्सवत्माक्षि येन सौख्यं लभाम्यहम् अश्वदायि च गोधायि जलधायि महाबले धनं मे धृतां देवीं सर्वकामार्थसिद्धये सहृतं अजानां भवति माता आयुष्मन्तं गौतमां चन्द्राभां लक्ष्मीभीषाणां सूर्याभां श्रीमेश्वरीं चन्द्रसूर्याग्निसगभां श्रीमहालक्ष्मी उपास्महे धनवज्रधनं वायुर्धनं सूर्योधनं वसः धनमिन्द्रहरुणमस्ते वैनदेहभगवद्देहमुत्रः सवन्भनः स्वाविनोमह्यददातु स्वामिनी नग्रतमात्सर्यभावने वन्दितज्ञानां भक्तानां श्रीयोक्तं जपेत् सदा वर्षन् देवहृदः रोहन् सरवीरान् ब्रह्मद्विषोदहे पद्मप्रिये पद्मिनि पद्महस्ते विष्णुप्रिये विष्णुमनोरगो मोक्षलक्ष्मीः श्रीलक्ष्मीर्लक्ष्मीश्च प्रसन्नां प्रसर्वदा वरान् कुशोभग्रां त्रैर्वहन्तीं कमलासनस्तां बालाकुलित्रां त्रिनेत्रां वदेहम्बां जगदीश्वरीं तां सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोस्तुते महादेवी विद्महे विष्णुपत्नी धीमहि लक्ष्मी गणपतये नमः विजय गणपतये नमः अभिषेकस्नानं हर्पयामि स्नानान्तरं शुद्धोदकस्नानं हर्पयामि शुद्ध आचमनीयं हर्पयित्वा स्नानान्तरं शुद्ध आचमनीयं हर्पयित्वा स्नापयामि शुद्धोदकस्नानं च करिष्ये हिरण्यवर्णाश्रितयत्पावकाः याश्यपोयास्मिन्द्रः निरूपास्नानापः षड्वत्यो नाहन्तो अभिषेकस्नापयामि स्नानान्तरं शुद्धोदकस्नापयामि
स्नापयामि अखण्डायारोग्यमतानुग्रह सिद्धिरस्तु विजयगणदेवतागहनमङ्गलाय श्रीमन्तो महान्तो गृह्णन्तु तदास्तु विजयगणदेवता सम्पूर्णनुग्रह कृपाकटाक्ष सिद्धिरस्तु तदास्तु पुत्रव विघ्नहतानुग्रह कृपाकटाक्ष सिद्धिरस्तु तदास्तु सद्यासञ्जयमानस्य कामाः करिष्ये महागणादेवताभ्यः अभिषेक स्नापयामि स्नानान्तरं शुद्धोदक स्नापयामि शुद्ध आचमनीयं हत्वा स्नापयामि